व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनगमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपुटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं तृतीयाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। तत्र पूर्वत एव आत्मनुसर्गेकः इति सूत्रस्य व्याख्यानं साम्प्रतं चलति। अद्य तत्र विचारः भवति यत् यः विचारः पूर्वम् आगतः यत् अत्र फे इति धातुः वर्तते, तत्र सम्प्रसारणस्यापि प्राप्तिः भवति क प्रत्यये कृते सति, एवं आत्मस्यापि प्राप्तिर्भवति। पूर्वं सम्प्रसारणं स्यात् आत्मं वा स्यात् इति विचारः तत्र प्रचलितः आसीत्। तत्रैव तत्र प्रश्नः विहितः भाष्यकारेण, एवं तर्हि इदं सम्प्रदार्यम् आकारलोपः क्रियतां पूर्वत्वम्, अर्थात् पूर्वं सम्प्रसारणं चेत् भवदीनां तर्हि सम्प्रसारणे सति अत्र सम्प्रसारणाच्च इति पूर्वरूपस्य प्राप्तिर्वर्तते, वे इति एकारस्य आत्मस्य प्राप्तिर्वर्तते। तत्र किं स्यात्, पूर्वम् आत्त्वे कृते तस्य आकारस्य लोपः भवतु अथवा अत्र पूर्वरूपं भवतु, किम् अत्युक्तं भवतु। भाष्यकारेण समाहितं किमत्र कर्तव्यं, परत्वात् आकारलोपः, परत्वात् आकारस्य लोपः करणीयः क्वे इत्यतः अनन्तरं सम्प्रसारणं भवितुमर्हति। तत्र भाष्यकारः तस्य विषये कथयति, एवं कृते न सिद्ध्यति, यतो हि अन्तरङ्गत्वात् पूर्वत्वं प्राप्नोति। तत्र पूर्वरूपं यत् कार्यं तत्र अन्तरङ्गं वर्तते, अतः अन्तरङ्गत्वात् पूर्वरूपं पूर्वं स्यात्, अनन्तरम् आकारस्य लोपः स्यात्। एवं तर्हि वारणादाङ्गं बलीयः इत्याकारलोपः भविष्यति। तदा इत्थं कश्चन पठति चेत् तस्मिन् विषये भाष्यकारः कथयति, अत्र एका परिभाषा वर्तते, वारणादाङ्गं बलीयः, अर्थात् वर्णोद्देशकं यत् कार्यं तदपेक्षया अङ्गोद्देशकं यत् कार्यं तद्बलवत् भवति। तस्मात् हेतोः अत्र अङ्गोद्देश्यकार्यापेक्षा अत्र आङ्गकार्यं वर्तते आकारलोपकार्यं। तस्मात् हेतोः आकारलोपः अत्र भविष्यति, अनन्तरं पूर्वरूपादिकार्यं भविष्यति। पुनः अत्र एतस्य भिन्नरीत्या समाधानं भाष्यकारः प्रस्तौति। एवं तर्हि इदं यः सम्प्रदार्यम् आकारलोपः क्रियतां सम्प्रसारणमिति किमत्र कर्तव्यं, परत्वात् आकारलोपः। तत्र उच्यते नित्यं सम्प्रसारणं कृतेपि आकारलोपः प्राप्नोति अकृतेपि, अर्थात् आकारलोपः नित्यः। अत्र सम्प्रसारणं नित्यं वर्तते, आकारलोपः कृतेपि तत्र सम्प्रसारणस्य प्राप्तिर्भवति अकृते भवति। तदा उच्यते आकारलोपोऽपि नित्यः, कृतेपि सम्प्रसारणे प्राप्नोति अकृतेपि, सम्प्रसारणे कृतेपि आकारस्य लोपस्य प्राप्तिर्वर्तते अकृते वर्तते। उच्यते अनित्यः आकारलोपः, न हि कृते सम्प्रसारणे प्राप्नोति, अर्थात् सम्प्रसारणे कृते अत्र आकारस्य लोपस्य प्राप्तिर्नास्ति। कथं वर्तते आकारस्य लोपस्य प्राप्तिर्नास्ति, अन्तरङ्गे पूर्वत्वं वर्तते, यतो हि तत्र पूर्वरूपम् अन्तरङ्गं, तत् आकारलोपं प्रबाध्य पूर्वं तत्र पूर्वरूपं भविष्यति, अनन्तरं तत्र चेत् तस्य प्राप्तिः वर्तते आकारलोपस्य भविष्यति। उच्यते यस्य लक्षणान्तरेण निमित्तं भिन्नते न तद् अनित्यम्, अर्थात् यस्य लक्षणान्तरेण अन्येन सूत्रेण निमित्तं भिन्नते निमित्तं नश्यते, न तद् अनित्यं, तत् अनित्यं भवति। न च सम्प्रसारणमेव आकारलोपस्य निमित्तं, यदा उच्यते सम्प्रसारणेन आकारलोपस्य निमित्तं
बिहन्ति न तत्र पूर्वरूपं बिहन्ति तदा उच्यते अवश्यं लक्षणान्तरं पूर्वत्वं प्रतीक्षा। अर्थात् तत्र अन्येन लक्षणेन यद् पूर्वरूपस्य अर्थात् सम्प्रसारणच्च इति सूत्रस्य अत्र पूर्वरूपस्य प्राप्तिर्भवति तस्य प्रतीक्षां विदधाति। अनन्तरं तत्र सम्प्रसारणे सत्यं तत्र आकारलोपस्य अत्र निमित्तस्य हानिर्न भवति अपि पूर्वरूपे कृते सति निमित्तस्य हानिर्भवति। एवं उभयोः नित्ययोः अत्र नित्यं द्विविधम् आकारलोपोऽपि नित्यं वर्तते एवं अत्र सम्प्रसारणमपि नित्यं वर्तते। तर्हि किं स्यात् अत्र उभयोः नित्ययोः परत्वात् आकारलोपः अत्र भविष्यति। आकारलोपे कृते सम्प्रसारणे कृते यणादेशेन सिद्धं रूपम् आह्वः प्रह्वः इति भविष्यति न कश्चन दोषः इति अत्र समाहितवान्। तदा उच्यते एवमपि न सिद्ध्यति। अर्थात एवं भूतः यः विचारः भवद्भिः अत्र प्रस्तुतः तेन विचारेणापि एतस्य प्रयोगस्य सिद्धिर्न भवितुमर्हति। कथं यः अनादिष्टात् अचः पूर्वः तस्य विधिं प्रति स्थानिभावः। अर्थात यः अच एवं भूतः वर्तते यत्र अनादिष्टः वर्तते अर्थात कुत्रापि तस्य आरोपादि कार्यं न कृतं वर्तते। तो तत्र अनिष्टादचः पूर्वः यः भवति तस्य विधिं प्रति स्थानिभावः तस्य विधिं प्रति अत्र स्थानिभावः भवति। अर्थात अत्र तत् अचः पूर्वस्य विरुद्धौ इति सूत्रेण अत्र स्थानिभावः स्यात्। तो अनिष्ट आदिष्टात् एषः अचः पूर्वः भविष्यति। तो आदिष्टात् अचः अर्थात यः अत्र अतिदेशेन संप्राप्तः अच वर्तते ततः अचः पूर्वः अत्र भवति अर्थात पूर्वरूपम् अत्र भविष्यति। आफे आफः इत्यत्र प्रफः इत्यत्र एवं अत्र कथितं वर्तते। यतो हि अत्र यः सम्प्रसारण वकारस्थाने उकारः सञ्जातः उकारश्च अनादिष्टात् अचः पूर्वः न भवति। एवं आदिष्टात् पूर्वः वकारः वर्तते तदादेशस्यापि स्थानिवद्भावात् अत्र अनादिष्टः पूर्वत्वं भविष्यति। एवं यत् कथितं वर्तते तत् तथा कथनं नास्ति। यतो हि शास्त्रीयकार्यसिद्धेः अस्थानिभावः विधीयते न तु अनादिष्टादिचः पूर्वत्वे लौकिके अर्थात् स्थानिभावः तत्रैव भवति यत्र शास्त्रीयकार्यस्य प्राप्तिर्भवति अन्यथा तत्र स्थानिभावस्य प्राप्तिर्न भवति। अग्रे तत्र विचारः भवति एवं तर्हि आकारलोपस्य असिद्धत्वात् उमगादेशः न भविष्यति। यः दोषः पूर्वं दत्तः आसीत् एतस्मिन् प्रसंगे यत् तत्र उमगालोपः तत्र के हि सति सम्प्रसारणं प्रसज्ये सम्प्रसारणे कृते सम्प्रसारणस्य पूर्वत्वे उमगादेशः आहुव इत्येतद्रूपं प्रसज्येत इत्ययं दोषः पूर्वं दत्तः आसीत्। तस्मिन् विषये अत्र भाष्यकारः अत्र कथयति एवं तर्हि च आकारलोपस्य असिद्धत्वात् यः आकारलोपः अत्र कृतः वर्तते सः असिद्धः भविष्यति। तस्य असिद्धत्वात् तत्र उमगादेशस्य प्राप्तिर्न भवितुमर्हति इति अत्र समाहितम्। कथम असिद्धत्वं भविष्यति असिद्धवदत्राभावात् इति सूत्रव्यवस्थया अत्र सिद्धः। यतो हि तत्र कृताभिः कर्तव्याभियं प्रति कृताभियम् असिद्धं भवति इति एतस्य कथनस्य आशयः। एवं तदा एतस्मिन् विषयेपि अत्र विचारः अग्रे प्रवर्तते। इहापि तर्हि आकारलोपस्य सिद्धत्वात् उमगादेशः न भविष्यति। जुहवतुः जुहुवुः अत्र हुदानादनयोः धातुः वर्तते। अतुस् इति प्रत्ययः तत्र अतुस् इति प्रत्यये तत्र हु अतुस् इत्यवस्थायाम् अत्र द्वित्वादिकारी कृते सति जुहु अतुस् इत्यवस्थायाम् अत्र उवङ् सति जुहवतुः उस तत्र झी प्रत्यय झेर तत्र झी स्थाने जुसी आदेशे तत्र उस इति आदेशे तो हडालमा इति सूत्रेण अत्र झी स्थाने उस इति आदेशः भवति। तत्रापि उवङ् सति जुहोः इति रूपं जायते।
अत्रापि आकारलोपस्य असिद्धत्वात् अत्र हुए इति धातुः अपि एतत्र हुए इति धातुः सम्प्रसारणे सति हु इति भवति। अनन्तरं तत्र द्वित्वादिकार्ये कृते सति लिटि लकारे जुहुवतुः जुहुवुः इति रूपं जायते। अत्र आकारलोपस्य सिद्धत्वात् उमगादेशः न भवति इति कश्चन अत्र प्रतिपाद्यते अनिष्टं कथयति। तदा उच्यते अस्त्यत्र विशेषः। अत्र तत्र विशेषः कश्चन वर्तते। कः विशेषः? अकृते अत्र आत्वे पूर्वत्वं भवति। अर्थात वे इति रूपं वर्तते, आत्मस्य प्राप्तिः वर्तते, सम्प्रसारणस्य पूर्वरूपस्य प्राप्तिः वर्तते। तदा आत्वे कृते अकृते आत्वे अर्थात आत्वं आत्वा तत्र अकृते अत्र आत्वे आत्वा देशात् पूर्वमेव यदा सम्प्रसारणं भवसि हुए वकारस्य सम्प्रसारणम् भवति सम्प्रसारणे सति पूर्वरूपं जायते। अत्र आकारलोपस्य प्राप्तिरेव नास्ति। अतएव अकृते अत्र आत्वे पूर्वत्वं भवति। अत्र पुनः शंका जायते किं करणीयमस्ति। इदं संप्रदाय आत्मं क्रियतां पूर्वत्वमिति अर्थात रूपं करोतु पूर्वम् अथवा आत्मं करोतु किं कर्तव्यम् उच्यते परत्वात् पूर्वरूपत्वमेव करणीयम्। अर्थात मे इति धातु यदा अत्र क प्रत्ययः भवति अथवा एवं तत्र एवं तस्याम् अवस्थायाम् अत्र पूर्वं सम्प्रसारणं भवति, अनन्तरं पूर्वरूपं भवति, अनन्तरम् आत्वादेः प्राप्तिरेव नास्ति। अतः आत्मस्य स्थाने भावस्य प्रसङ्गः एव न वर्तते इति एतस्य विषयस्य तात्पर्यं वर्तते। उच्यते सम्प्रसारणं नित्यं कृतेऽपि आत्वे प्राप्नोति अकृते। यतोहि सम्प्रसारणं यद् वर्तते तत् नित्यं वर्तते। अतः कृतेऽपि आत्वे प्राप्नोति अकृतेऽपि कृताकृतप्रसङ्गे विधिरनित्यः भवति। अत्र तु आत्वं नित्यं वर्तते। अतः आत्मस्य नित्यसत्त्वात् पूर्वम् आत्म तत्र कृतेऽपि आत्वे पूर्व सम्प्रसारण पूर्वरूपे कृते आत्मस्य आवश्यकता एव नास्ति। उच्यते आत्ममपि नित्यं कृतेऽपि सम्प्रसारणे प्राप्नोति अकृतेऽपि। सः तत्र तस्य कथनस्य आशयः सम्प्रसारणे कृते सति आत्मं भवितुम् अर्हति, किन्तु एवं नास्ति। उच्यते अनित्यम् आत्मं न हि कृते सम्प्रसारणे प्रादुपरत्वात् पूर्वत्वेन भवितव्यम्। अर्थात यदा सम्प्रसारणं भवति सम्प्रसारणे पूर्वरूपं जायते तदा पुनः तत्र आत्मस्य प्राप्तिरेव न हि कृते सम्प्रसारणे प्राप्नोति परत्वात् पूर्वत्वेन भवितव्यम्। अर्थात परत्वात् पूर्वरूपं स्यात् आत्मस्य प्राप्तिरेव नास्ति। अत्र समाधानं दीयते। यस्य लक्षणान्तरे निमित्तं भिन्नते तत् अनित्यं। यस्य शास्त्रस्य लक्षणान्तरेण लक्षान्तरेण अन्येन लक्षणेन निमित्तं विहन्यते तत् अनित्यं न भवति। न च सम्प्रसारणम् एव आत्मस्य निमित्तं विहन्ति। अत्र सम्प्रसारणं निमित्तं भवति। कथम् आत्मस्य निमित्तं विहन्ति सम्प्रसारणम्? अवश्यं लक्षान्तरेण पूर्वत्वं प्रतीक्ष्य। यतोहि तत्र लक्षणान्तरेण यत् पूर्वत्वं प्राप्तं भवति तस्य प्रतीक्षां विदधाति। अनन्तरम् उभयोः नित्योः परत्वात् अत्र आत्मं यद् उभयोः नित्यता वर्तते तर्हि परत्वात् अत्र आत्मं भविष्यति। आत्वे कृते सम्प्रसारणात् कृते सम्प्रसारणं भविष्यति इति समाधानम् अत्र दत्तं। तस्मिन् विषये अत्र उच्यते एवं तर्हि पूर्वत्वे योग विभागः करिष्यते। अत्र योग विभागः भवति। कः योग विभागः? सम्प्रसारणात् परः पूर्व तत्सम्प्रसारणात् च इत्यत्र सम्प्रसारणात् इति योग विभागः। सम्प्रसारणात् परः पूर्वो भवति, ततः एङः एङश्च सम्प्रसारणात् पूर्वो भवति। अत्र एवं अत्र विग्रहः भवति। यतोहि अत्र सूत्रस्य तत्र या स्थितिः वर्तते सम्प्रसारण विधायकस्य पूर्वरूप विधायकस्य तस्य एवं स्थितिरस्ति। अत्र तत्र
संप्रसारणाच्च इति यत् सूत्रं वर्तते तदनन्तरम् एङ्गः पदान्तात् दति इति सूत्रं वर्तते। अत्र संप्रसारण सूत्रे अमिपूर्वः इत्यस्य पूर्व इत्यस्य तत्र अनुवृत्तिर्भवति। तेन संप्रसारणात् दचि परे पूर्वरूप एकादेशः स्यात् इति एवं रूप अर्थात् तस्य निष्पद्यते। अनन्तरम् एङ्गः पदान्तात् दति इति सूत्रं वर्तते। अत्र भाष्यकारः कथयति संप्रसारणाच्च एङ्गः पदान्तात् दति इत्यनयोः सूत्रयोः तत्र विषये अत्र संप्रसारणात् इति प्रथमः योगः, तस्य अर्थः संप्रसारणात् परः पूर्वः भवति, अर्थात् पूर्वरूपं भवति। ततः एङ्गः इति वर्तते। एङ्गः पदान्तात् दति इति सूत्रे एङ्गः इति भवति। एङ्गश्च संप्रसारणात् पूर्वः भवति। एङ्गस्थानिकं यत् कार्यं तत् संप्रसारणात् पूर्वः भवति। किमर्थमिदम्? अकृते आत्वे पूर्वत्वं यथा स्यात्, अर्थात् आत्वे अकृते अत्र पूर्वत्वं स्यात्। ततः पदान्ताद्दिति अत्र एवं पदान्ताद्दिति इति योगः भवति। एङ्गः इत्यस्य अनुवर्तनं भवति। तर्हि एङ्गः पदान्तात् अतिपरे पूर्वम् एकादेशः स्यात् इत्यर्थः तस्य निष्पद्यते। एवं योगविभागः अत्र कृतः वर्तते। तेन योगविभागसामर्थ्यात् अत्र अन्तरङ्गमपि आत्मं बाधित्वा पूर्वं संप्रसारणम् अनन्तरं पूर्वरूपम् अनन्तरम् उवङ् सिद्धो भवति। तेन जुहुवति जुहुवतुः जुहुवुः इति प्रयोगसिद्धिः भवतु परः इति समाहितं वर्तते। एतस्मिन् विषये अपि तत्र ग्रन्थकारः अर्थात् भाष्यकारः अत्र किमपि शङ्कते। यापि तर्हि अकृते आत्वे पूर्वत्वं स्यात् प्राह्वः आह्वः प्रह्वः, अत्रापि तथा स्यात्। अत्रापि कौ प्रत्ययः वर्तते। अकृते आत्वे अत्र पूर्वत्वं स्यात्, तेन आहुवः प्रहुवः इति रूपं स्यात्। कः अत्र विशेषः इति कश्चन प्रश्नः भवितुमर्हति। तस्मिन् विषये भाष्यकारः समादधाति। अस्त्यत्र विशेषः, अत्र कश्चन विशेषः वर्तते। अत्र आकारान्तलक्षणः क प्रत्ययः। अत्र यः क प्रत्ययस्य विधानम् अत्र अर्थात् धातुनोपसर्गे कः इति सूत्रेण यत् फे इति धातोः अत्र यः क प्रत्ययः भवति तर्हि आत्वं स्वीकृत्यैव तस्य प्राप्तिः भवति। यदि पूर्वम् आत्वं जायते, आत्वानन्तरम् अत्र आकारान्तात्म आकारान्तं धातु मत्वा अत्र वा इति धातु मत्वा अत्र क प्रत्ययः आतुरुपसर्गे कः इति सूत्रेण भवति। अतएव अत्र भाष्यकारः कथयति अत्र यः कः प्रत्ययः तत् साधारणः कः प्रत्ययः नास्ति, अपितु आकारान्तलक्षणः कः प्रत्ययः, अर्थात् आकारान्तात् धातोः अत्र क प्रत्ययस्य विधानं भवति। तेन अनेन अवश्यम् आत्मं प्रतीक्षम्, अतः अत्र आत्मस्य प्रतीक्षा पूर्वं करणीय एव। तो लिट् पुनः अविशेषण धातु मात्रात् विधीयते। अत्र लिट् लकारः यः वर्तते धातु मात्रात् सामान्येन अविशेषण सामान्येन विधीयते। नित्यं प्रसारणं यः यण् वर्णादाङ्गं पूर्वत्वं न, अत्र नित्यं संप्रसारणं तत्र नित्यं संप्रसारणं हो यण् वारणादाङ्गं न पूर्वत्वम्। अत्र ह्वे धातुः इत्यत्र संप्रसारणं नित्यं भवति। यण् वारणात् आङ्गं पूर्वत्वं न भवति। यण् कार्यं वारणात् अत्र वारणादाङ्गात् इति सूत्रेण वार्तिके परिभाषया च अत्र किं न भवति, आङ्गं पूर्वत्वं न भवति। आङ्गकार्यम् अङ्गोदेशकं यत् पूर्वरूपं कार्यं तत् पूर्वं न भवति। तत्र पुनः विचारः जायते यः तत्र अनादिष्टादचः पूर्वः तत्कार्यस्थानिवत्वं हि, अर्थात् अनिष्टादचः तथा स तत्र स्थानीयभावेन सम्प्राप्तः हि अच्, सः अचः पूर्वं तत्कार्ये स्थानिवत्वं हि
पूर्वं तत्कार्ये अर्थात तस्मिन् कार्ये कर्तव्ये किं भवति अत्र अस्थानिवत्वम् अस्थानिवत् भावः अत्र प्रवर्तते। प्रोवाच भगवान् कात्याः कः प्रोवाच एवं भगवान् कात्याः कात्यानां कात्यायनः आचार्य कात्यायनः अतः भगवान् शब्देन तस्य कथनं वर्तते तेन असिद्धिर्यणस्तु ते तेन अत्र यणः असिद्ध भवति यणः सिद्धः न भवति। अतः को लिंग नेगः पूर्वं सिद्धः अभस्तथा सति तो अतः अर्थात आकारान्तात् लिट् न एगः पूर्वः सिद्धति अर्थात अत्र आवह इत्यत्रापि पूर्वत्वं स्यात् अत्र क प्रत्यय कृते से अतः क प्रत्यय कर्तव्ये पूर्वम् एव आत्मं भवति पूर्वम् आत्मम् अत्र जायते वावमश्य इति ज्ञापकात् आकारान्तात् अत्र क प्रत्यय कर्तव्ये पूर्वमेव आत्मं भवति ततः तन्निमित्तः अत्र प्रत्ययः जायते इति तात्पर्यम् एतस्य इत्थम् अत्र आत्मनोसर्गे कः इति सूत्र विषये विचारः अत्र जातः। अग्रे अत्र सूत्रं वर्तते सुपिस्थः अत्र कर्मण्यणि इति सूत्रेण कर्मणि इत्यस्य अत्रापि अनुवृत्तिर्भवति अण् इत्यस्यापि अनुवृत्तिः न भवति यतो हि आत्मनोसर्गे कः इति सूत्रेण अत्र आतः इत्यस्य अनुवृत्तिर्भवति। सुपिस्थ इति सूत्रस्य अर्थः जायते सुबन्ते उपपदे तिष्ठते क प्रत्ययः भवति। सुबन्ते उपपदे तिष्ठते नाम स्था धातुः क प्रत्ययः भवति। अत्र प्रयोगः वर्तते समस्थः विषमस्थः समे तिष्ठति इति समस्थः विषमे तिष्ठति विषमस्थः अत्र सम्पूर्वकात् स्था धातोः विषमपूर्वकात् तत्र समः तिष्ठति समः विषमः इति समः समानवाची विषमवाची इति शब्दो एतो वर्तेते तो समे तिष्ठति विषमे तिष्ठति इति विग्रहे अत्र समपूर्वकात् सुबन्तात् समपूर्वकात् स्था धातुः अत्र क प्रत्ययः भवति तेन क प्रत्यये तत्र अन्यानि आवश्यकानि कार्याणि विधाय च समस्थः विषमस्थः इति रूपं निष्वर्तते। अत्र योग विभागः किमर्थः कृतः इति काशिका ग्रन्थः विचारयति। सुपीति योग विभागः कर्तव्यः सुपीति योग विभागः कर्तव्यः अर्थात सुपि आकारान्तेभ्यः सुपि उपपदे आकारान्तेभ्यः धातुभ्यः क प्रत्ययः भवति यथा द्वाभ्यां पीयते दीपः पादेन पीयति इति पादपः कच्छेन पीयति इति कच्छकः कच्छपः एवं रूपेण अत्र एते प्रयोगाः सिद्ध्यन्ते। ततस्थ इति योग विभागः करणीयः स्थश्च सुपि क प्रत्ययो भवति अर्थात तत्र सामान्येन तत्र सुबन्त उपपदे का प्रत्ययः भवति स्था धातोः एकः अर्थः सः अर्थः भवति सुपि इति योग विभागात् एवं स्थ इति योग विभागात् अपि स्थश्च सुपि क प्रत्ययो सुपि उपपदे स्था धातोः क प्रत्ययः भवति इति स्थ इति योग विभागस्य अर्थः अत्र जायते। एतस्य प्रयोजनं किमर्थमिदं कर्तरि पूर्वयोगः अनेन भावे यथा पूर्वयोग अर्थात सुपि इति योगेन कर्तरि प्रत्ययः भवति स्थ इति योग विभागेन कर्तरि पूर्वयोगः अनेन भावेपि योगः यथा स्यात् अर्थात एवं रूपेण अत्र सम्यक् विचारः अत्र काशिकाकारेण कृतः वर्तते। अत्रैव द्वाभ्यां पीबति इति दीपः कच्छेन पीबति इति कच्छपः एतस्य सम्यक् स्वरूपस्य प्रस्तुतिः भवति। अत्र किमर्थम् इदम् इति शङ्कते काशिकाकारः अत्र कर्तरि पूर्वयोगः अर्थात् सुपि इति योगः कर्तरि भवति स्थ इति योगः भावे भवति अर्थात् ये तत्र यत्र कर्तरि प्रत्ययः तत्र अनेन बोधः यत्र एवं भूतं स्थलं वर्तते यत्र भावे योगः भवतु तर्हि तत्रापि इयण् प्रत्ययः भवति एवं शोभनः। अग्रे तत्र विचारः अत्र कृतः वर्तते
किमर्थमिदं कर्तरि पूर्वयोगः अनेन भावे यथा स्यात् आखूनाम् उत्थानम् आखुत्थः तत्र भावे प्रत्ययः वर्तते क प्रत्ययः एवं शलभोत्थः शलभः उत्तिष्ठन्ति शलभोत्स्थः एवं रूपेण एतस्य सूत्रस्य व्याख्यानसमये एते प्रयोगाः अत्र वर्तन्ते। अग्रेपि तत्र काशिकाकारः विचारति इतः उत्तरं कर्मणि इति च सुप् इति च द्वयमपि अनुवर्तते। अत्र सुप् इत्यस्यापि अनुवृत्तिर्भवति सुपिस्था इति सूत्रेण। एवं अत्र कर्मणि सूत्रेण कर्मणि इत्यस्यापि अनुवृत्तिर्भवति। तेन सकर्मकेषु धातेषु कर्मणः इत्येतत् उपतिष्ठते अन्यत्र सुप् इति। यत्र कर्मणि प्रत्ययः तत्र कर्मणः भवति स्वरूपम् एवं तत्र अन्यत्र अर्थात् भावे यदा प्रत्ययः तदा सुप् इति योगः वर्तते। एवं रूपेण अत्र काशिका ग्रन्थे विचारः समागतः। भाष्यकारः एतस्मिन् सूत्रे किं मुख्यतया विचारयति इति तावत् अवलोकनीयं वर्तते। भाष्यकारः केवलम् एतदेव अत्र निरूपयति सुपिस्थो भावे च सुपिस्थ इत्यत्र भावे च इति वक्तव्यम्। यतोहि अत्र कर्तरिकृत् इति कृत् इत्यस्य निवृत्तिः अतः सर्वेऽपि प्रत्ययाः कर्तरि भवन्ति इति कृत्वा अत्र भावे विधानं न भवितुमर्हति। अतः अत्र भावे विधानाय अत्र वार्तिकम् एवं योजनीयं भवति यत् सुपिस्थ इत्यत्र भावे च अर्थात् सुप् पदे स्था धातोः कर्तरि क प्रत्ययः भवति भावे च एवं रूपेण अत्र विधानाय तथा करणीयम् अत्र वर्तते। तेन इहापि यथा स्यात् आखूत्थोः आखूत्थः वर्तते श्योनोत्थः वर्तते शलभोत्थः वर्तते एवं रूपेण अभिप्रयोगः कश्चन भवतु एतदर्थम् अत्र विचारः करणीयः वर्तते। अस्तु तर्हि अत्र प्रश्नः भवति तर्हि एतद् वक्तव्यं वा? तदा अत्र अग्रे विचारः सञ्जातः यत्र योग विभागात् सिद्धम् तत्र प्रश्नः भवति अत्र सुपि स्थो भावे च अत्र भावे च इति वक्तव्यं वा न वा वक्तव्यम् इति प्रश्नः। तर्हि वक्तव्यं भाष्यकारः कथयति न वक्तव्यम् योग विभागात् सिद्धः। अत्र योग विभागः भविष्यति। कः योग विभागः स्यात् योग विभागः कृष्यातो अनुसर्गे कः इति एकः योगः अतः कारान्ताभ्यः धातुभ्यः अनुसर्गेभ्यः क प्रत्ययः भवति तच्च सुपिस्थः इति सूत्रं वर्तते। सुपिच अतः को भवति सुपिच अतः को भवति सुपिच इत्यनेन अत्र किं जातं किं भवति वा एतस्मिन् विग्रहे तत्र अतीव शोभनतया अत्र व्याख्यानं वर्तते। अर्थात् अत्र शेनोत्थः सबलोत्थः इत्यत्र कार्यविधानाय अत्र भावे च इति कथनस्य आवश्यकता नास्ति न वक्तव्यं तत्र वक्तव्यं न वक्तव्यं। योग विभागः सिद्धः योग विभागः करिष्यते आतो अनुसर्गे कः आतो अनुसर्गे कः भवति ततः सुप् इति योगः सुपि च अतः को भवति एतस्याम् अवस्थायां तत्र किं जायते यत् अत्र सुपि इति एकः एव सुपि चातः को भवति अर्थात् सुपि पदे आकारान्त धातोः कः प्रत्ययः भवति। कच्छेन पिबति इति कच्छपः कटाहेन पिबति कटाहपः एवं रूपेण अत्र प्रयोगः साधितः। द्वाभ्यां पिबति इति द्विपः ततः अत्र स्थ इति योग विभागः तस्य स्था भवति स्वश्च स्था भवति। एवं अत्र भावे यथा स्यात् अत्र भावे इति सञ्जातः। अग्रे तत्र विचारः भवति कः विचारः भवति कृतोऽनुखल्वे तद्भावे भविष्यति न पुनः कर्मादिष्वपि कारकेषु। अत्र प्रश्नः भवति भावे एव कथं चिन्तितं भवता कर्मणि अपि स्यात् तो कर्मणि विषये कथं न चिन्तनं जातं कुतो हि खल्वे तत्
भावे भविष्यति न पुनः कर्मादिषु अर्थात कर्मणि कर्तरि च न भविष्यति वा उच्यते योग विभागात् अयं कर्तुः अपकृष्यते योग विभागात् अत्र कर्तुः अपकर्षणं भवति तेन च अन्यस्मिन् पक्षे अन्यस्मिन् अर्थे आदिश्यते तथा अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति। एवं अत्र विचारः कश्चन सञ्जातः अग्रे अतएव अग्रे भाष्यकारः अत्र प्रस्तौति योग विभागात् अयं कर्तुः अपकृष्यते। अत्र योग विभागात् अयं तत्र कर्तुः अपकृष्यते कर्तुः अत्र अपकर्षणं भवति न च अन्यस्मिन् अर्थे आदेशः अन्यस्मिन् अर्थस्य तत्र आदेशनं न भवितुमर्हति। कथम् अनिर्दिष्टार्थाः च प्रत्ययाः स्वार्थे भवन्ति येषाम् अर्थनिर्देशः कथञ्चिदपि नास्ति एवं भूताः ये साधवः वर्तन्ते ते तान् समस्तान् तत्र सर्वान् अत्र कार्यं भवति योग विभागात् अयं कर्तुः अपकृष्यते न च अन्यस्मिन् अर्थे आदेशः तस्य अपकर्षणं न भवति। कथम् अनिर्दिष्टास्य प्रत्ययाः स्वार्थे भवन्ति येषां प्रत्ययानाम् अर्थाः निर्दिष्टाः सन्ति ते सर्वे स्वार्थेनां प्रकृत्यर्थे भवन्ति। तद् यथा गुप्तिज् कितिभ्यः सन् अत्र यावो दिभ्यः कन् इति यत्उक्तं वर्तते सोऽसौ स्वार्थे भवन मात्रे भविष्यति। तो एवं एतस्यापि सूत्रस्य विचारः अत्र सम्पन्नः। अग्रिमं सूत्रं वर्तते तुन्दिशोकयोः परिमृजापनुदोः इति सूत्रं वर्तते। अत्र कीदृशं चिन्तनं वयं चिन्तयामः। पूर्वं काशिका ग्रन्थे तुन्दिशोकयोः परिमृजापनुदोः अत्र तुन्दिशोकयोः कर्मणोः उपपदयोः परिपूर्वक मृज धातोः अपपूर्वक नुद धातोः अत्र किं भवति क प्रत्ययः भवति तेन तुन्द परिमृजः शोकापनुदः इति अत्र स्वरूपं जायते। आलस्य मुखाहरणयोः इत्यपि कश्चन विचारः अत्र भवति यत् परिमृज अर्थे अपनुद अर्थे तुन्दपूर्वक धातोः मृज धातोः शोकपूर्वक मृज धातोः तो तुन्दपूर्वक मृज धातोः अत्र परिपूर्वक तुन्दपूर्वक परिमृज धातोः अर्थात परि उपसर्ग विशिष्ट मृज धातोः अत्र का प्रत्ययः भवति। एवमेव शोकाप्रोदनार्थे अपि अत्र अच् प्रत्ययः जायते भवति। इत्थम् अत्र एतस्मिन् सूत्रे अग्रे तत्र विचारयन् अत्र काशिकाकारः कथयति आलस्य सुखाहरणयोरिति वक्तव्यम्। अलसस्तुन्द शुक परिमृज उच्यते। तो एवं अत्र अर्थात आलस्य सुखाहरणयोः आलस्य इति सुखाहरण इति उपपदयोः सतोः अर्थात एतस्य अनयोः उपपदयोः सतोः अत्र किं भवति क प्रत्ययः भवति। आलस्य सुखाहरणयोरिति आलस्यार्थे सुखार्थे च तो आलस्यार्थे अत्र अलसः तुन्द परिमृजः उच्यते। एवं तत्र आकारमात्रस्य इत्थम् अत्र विचारः अलस तुन्द परिमृज उच्यते। तुन्द परिमृजम् एव अन्यः सुखस्य आहर्ता शोकापनुदः अर्थात शोकापनुदेव अत्र अन्वयः एवं रूपेण अत्र विचारः कृतः। अग्रे अत्र कापणव्यादिभ्य उपसंख्यानम् इति विषये अत्र कार्यं भवति। यथा अत्र विचारः जायते मूलबीजो रथः न कुखानि भो नुकृति धनुकृति
कागहित्वा काक हा हा काक गुहास्तिला मोदते कौमुदे कुतूहलम इति। एवं तत्र कश्चन विचारः भगवता भाष्यकारेण विहितः। अग्रे अत्र काशिका नारायण तत्र भाष्यकारः किम् अत्र व्याख्यानं करोति, कथं व्याख्याति तत् उच्यते। तुन्दशोकयोः परिमृजो नुदोः इत्यत्र आलस्य सुखहरणयोः इति वक्तव्यम्। आलस्य पूर्वक यह मृज धातु, सुख पूर्वक यह ह्री धातु, तस्मात् अत्र कर्मणि लकारः भवेत्। इत्थम् अस्माभिः कर्तुं तत्र इष्यते। एवं एतस्मिन् विषये अत्र ग्रन्थकारः कथयति, भाष्यकारः, तुन्द परिमृजः अलसः तथा तुन्द परिमृजः इति यन्निपातं तत्र अलसस्य कृते जातं शोकापनुदः पुत्रः जातः इत्यस्य विषये अत्र शोक विषयं तत्र तस्मिन् विषये अत्र विचारः भवति। परिमृजापनुदोः इत्यस्य आलस्य सुखाहरणयोः इति वक्तव्यम्, अर्थात् तुन्द परिमृजः अलसः इति प्रयोगः भवति। शोकापनुदः पुत्रः जातः, तो यो ही तुन्दम परिमाष्टिम्ब एवं अग्रे अत्र उच्यते तुन्द परिमृजः अलसः। अत्र तुन्द परिमृजः अलसः शोकापनुदः पुत्रो जातः यो हि तुन्दम परिमाष्टि तुन्द परिमार्जैः सह भवति। यश्च शोभक यश्च शोक मनुदस्सी एवं भूतः। एवं अग्रे अत्र विचार्यते यो हि तुभ्यं परिमार्षि तुन्द परिमार्जः सभो। अर्थात सामान्य रूपेण यदा क प्रत्ययः न क्रियते, अत्र निपातनात् कार्यं न क्रियते, तर्हि तुन्दिभिः अत्र विग्रहः किं स्यात्? तर्हि विग्रहः स्यात् अत्र तुन्द्भिः तुन्द यो हि तुन्दम परिमार्ष, अर्थात् तुन्दम परिमार्ष इति तुन्द परिमार्जः अत्र अण् प्रत्यये कृते सति तुन्द परिमार्जः स्यात्। यश्च शोकम् उपनदति शोकापनोदः स भवति। यः शोकम् अनुपदति अर्थात् यः शोकं न परित्यजति स शोकापनोदः भवति, स शोकस्य नैव प्रवर्तते। एवं एतैः प्रतिपादितम्। अग्रे तत्र एतस्मिन् प्रकरणे भाष्यकारः प्रतिपादयति क प्रकरणे मूलभुजादिभ्यो उपसंख्यानं मूलविधेय संख्यान अर्थात् मूलभुजादिगणे पठिता ये शब्दाः तेऽपि क प्रत्ययान्ताः निपात्यन्ते। क प्रकरणे मूलभुजादिभ्यः उपसंख्यानं कर्तव्यं। विपुलो तत्र मूलविभुजो रथः अत्र उक्तं वर्तते। मूलभुजत्वात् एवं अग्रे अत्र विचारः भवति क प्रकरणे मूलभुजादिभ्यः उपसंख्यानं क प्रकरणे मूलभुजादिगण पठितेभ्यः धातुभ्यः उपसंख्यानं करणीयं तत्रार्थात् क प्रत्ययः कल्पनीयः इत्यर्थः। मूलबीजो रथः अत्रापि मूलं तत्र विभजति इति मूलविभुजः। अत्र यद्यपि अण् प्रत्ययस्य प्राप्तिः वर्तते किन्तु अणं प्रवाद्य अत्र क प्रत्यय विधानं भवति। मूलबीजो रथः नख मुखानि धनुंषि अत्रापि तथैव वर्तते। एवं काकगुहास्तिलाः सरसीरुहं कुमुदम्। एवं अत्र एतस्य प्रयोगः अर्थात् घ प्रति क विधानो सरसि सरस्यां वारोष्टे इति सरसीरुहं कौ मोदते इति अत्र भवितुमर्हति। इत्थम् एतस्य सूत्रस्य विषये विचारः भवति। अग्रे सूत्रं वर्तते गापोष्टक
गापोष्टक इति सूत्रस्य विचार प्रसंगे काशिकाकारः अत्र एतस्य सूत्रस्य स्वरूपं कथयति। कर्मणि तत्र कर्मण्युपसर्गे इति वर्तते, कर्मणि इति उपसर्गे इति च एतस्य अनुवृत्तिर्जायते। तेन गायते पितेश धातुः कर्मण्यः भवति। किमत्र एतस्य प्रयोजनम्? अत्र किमर्थम् एतत् कथनं वर्तते इति प्रश्नः अत्र जायते। एतस्मिन् विषये ते कर्मणि अनुसर्गे इति वर्तते। गायते पिबतेभ्यश्च धातुभ्यः, अर्थात् ये धातवः गायनार्थकाः अथ च पानार्थकाः वर्तन्ते, तेभ्यः उभयभ्यः धातुभ्यः कर्मणि उपपदे सति किं भवति? धातोः सुप्रत्ययः भवति। इत्थम् अत्र काशिका ग्रन्थे एतस्मिन् सूत्रे अत्र विचारः कश्चन समागतः। तस्यैव प्रसंगे अत्र भाष्यकारः कथयति सुराशीद्धोः पिबतेः। अत्र सुराशीद्धोः पिबतेः एतस्य किं तात्पर्यम्? तत्र अयं विचारः भविष्यति यत् सुरा इति सीधु इति अत्र पिब धातोः प्रयोगे अत्र क्षीरपा ब्राह्मणी इति प्रयोगः भवत्येव। शूरपा तो अत्र किं भवति? सुरासिद्धो पिबते, सुरासिद्धो पिबतेरिति वक्तव्यम्। अर्थात् शुरापूर्वक पाधातोः शीधु पूर्वक पाधातोः अत्र अणप्रत्ययः शीरप्वा सिद्ध्वा इति अत्र विचारितम्। अग्रे अत्र विचार्यते क्षीरपा ब्राह्मणी इति पिबतेरिति च वक्तव्यम्। पिबते इत्यपि भवति। या हि सुरां पाति सुरापा स भवति, या सुरां पाति स तु सुरापा भवति। तत्र वित्तता तथैव अक्षोणा वर्तते। एवं अग्रे सूत्रं तत्र भाष्यकारः अत्र यत् समादधाति क्षीरसिद्धोः पिबतेरिति वक्तव्यम् इयमाभूत् क्षीरपा ब्राह्मणी पिबतेरिति च वक्तव्यम्। अर्थात् तत्र पा धातोः अत्र पाने इति धातोः प्रयोगः भवति। यो हि सुरां पाति सुरापा स भवति। एवम् अत्रापि तथा विचारः अत्र समागतः। अग्रे तत्र वार्तिकं भवति बहुलं तणि, बहुलं तणीति वक्तव्यम्। अर्थात् किमिदं तणीति? तणीति इत्यस्य किं तात्पर्यं भवति? उच्यते संज्ञा छन्दसोर् बहुलं या ब्राह्मणी सुरापि भवति नैषां ते देवाः पति लोकम्। तत्र एवमस्ति, तत्र संज्ञा विषये छन्दः विषये अत्र एतत् सूत्रं प्रवर्तते। बहुलं तणीति वक्तव्यम्। किमिदं तणीति? संज्ञा छन्दसोर्ग्रहणं। तणीति न संज्ञा संज्ञायाम् अत्र छन्दसि च या ब्राह्मणी सुरापि भवति नैनां देवाः पतिलोकं नयन्ति। या ब्राह्मणी सुरापि भवति, सुरां पिबति इत्यर्थः स कदाचित् अपि पतिलोकं नैव गच्छति, स अत्रैव भवति। अग्रेपि अत्र एतस्य विषये विचारः अत्र आयाति। नैनां देवाः पतिलोकं नयन्ति। या ब्राह्मणी सुरापा भवति, या ब्राह्मणी वर्तते, आचार संपन्ना सुरापा वर्तते, नैष्णां देवाः पतिलोकं नयन्ति। तदेवाः ताम् एवं भूतां पत्नीं देवलोकं न नयन्ति। यह विचार नैव पालयति। इत्थम् अत्र एतस्य सूत्रस्य व्याख्यानम् अत्र संजातम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।